सुप्रभातं छात्राः, स्वागतं सर्वेषां दशमीकक्षायाम्। अद्य वयं दशमीकक्षायाः द्वितीयपाठस्य अभ्यासं कुर्मः। Welcome to all the boys to the 10th class. Today in the 10th class second lesson we are going to discuss about the exercises of the second lesson. Here we go. द्वितीयः पाठः बुद्धिर्बलवती। इदानीं प्रथमः अभ्यासः एकपदेन उत्तरता। अत्र पञ्चप्रश्नाः सन्ति। प्रथमं तावत् पञ्चप्रश्नान् पठामः। प्रथमं प्रश्नान् अवगत्य अनन्तरम् उत्तरं जानीमः। फर्स्ट exercise is ekpadena uttarata. Answer the questions with one word. First of all, let me read all the 5 questions and explain the meaning of these 5 questions. Then we will go to the answers. प्रथमः प्रश्नः बुद्धिमती कुत्र व्याघ्रं ददर्श? Where did Buddhimati saw tiger? Where did Buddhimati see the tiger? ख द्वितीयः प्रश्नः भामिनी कया विमुक्ता? The Bhamini is released by whom? ग सर्वदा सर्वकार्येषु का बलवती? Always in all works. What is the very strong thing? घ व्याघ्रः कस्मात् बिभेति? व्याघ्रः कस्मात् बिभेति? Tiger is scared of whom? प्रत्युत्पन्नमतिः बुद्धिमती किम् आक्षिपन्ति उवाच? So the lady Buddhimati, whom she was blaming and what she was blaming. Let us see the answers. Uttarani pashyamah. Ekapadena uttarata. Buddhimati kutra vyagram dadarsha? उत्तरं गहनकानने। एतत् सर्वैः स्पष्टं लेखनीयमस्ति, यतः एतत् भवतां परीक्षायाम् एकपदेन उत्तरत, पूर्णपदेन उत्तरत, व्याकरणांशान् च उत्तरत इति प्रश्नाः आगमिष्यन्ति। प्रथमः प्रश्नः बुद्धिमती कुत्र व्याघ्रं ददर्श? उत्तरं गहनकानने। द्वितीयः प्रश्नः भामिनी कया विमुक्ता? उत्तरं भयात्। भामिनी कया विमुक्ता? भामिनी कस्मात् विमुक्ता? भामिनी भयात् विमुक्ता। तृतीयः प्रश्नः सर्वदा सर्वकार्येषु का बलवती? उत्तरं बुद्धिः। सर्वदा सर्वकार्येषु का बलवती? बुद्धिः इति। चतुर्थः प्रश्नः व्याघ्रः कस्मात् बिभेति? उत्तरं मानुषात्। कस्मात्? मानुषात्। पंचमः प्रश्नः प्रत्युत्पन्नमतिः बुद्धिमती किम् आक्षिपन्ति उवाच? उत्तरं जम्बूकम्। उत्तरं जम्बूकम्। अग्रिम अभ्यासं पठामः। अधोलिखितानां प्रश्नानाम् उत्तराणि संस्कृतभाषया लिखत।
इदानीं पुनः अत्र पञ्चप्रश्नाः सन्ति। प्रथमं प्रश्नान् पठामः, अनन्तरं प्रश्नं पठित्वा उत्तरं लिखामः। प्रथमं प्रश्नान् पठामि। बुद्धिमती केन उपेता पितृगृहं चलिता? बुद्धिमती केन उपेता पितृगृहं चलिता? द्वितीयः प्रश्नः, व्याघ्रः किं विचार्य पलायितः? व्याघ्रः किं विचार्य पलायितः? तृतीयः प्रश्नः, लोके महतो भयात् कः मुच्यते? लोके महतो भयात् कः मुच्यते? चतुर्थः प्रश्नः, जम्बूकः किं वदन्? जम्बूकः किं वदन् व्याघ्रस्य उपहासं करोति? जम्बूकः किं वदन् व्याघ्रस्य उपहासं करोति? पञ्चमः प्रश्नः, बुद्धिमती शृगालं किम् उक्तवती? बुद्धिमती शृगालं किम् उक्तवती? इदानीम् एकैकशः प्रश्नं पश्यामः, तस्य उत्तरमपि जानीमः। प्रथमः प्रश्नः, बुद्धिमती केन उपेता पितृगृहं चलिता? बुद्धिमती केन उपेता पितृगृहं चलिता? इदानीं भवद्भिः पूर्णवाक्येन उत्तरं देयम्। In this exercise you have to answer in full sentence. बुद्धिमती केन उपेता पितृगृहं चलिता इति प्रश्नः। उत्तरं, बुद्धिमती पुत्रद्वयेन उपेता पितृगृहं चलिता। बुद्धिमती पुत्रद्वयेन उपेता पितृगृहं चलिता। द्वितीयः प्रश्नः, व्याघ्रः किं विचार्य पलायितः? व्याघ्रः किं विचार्य पलायितः? उत्तरं, व्याघ्रः व्याघ्रमारी काचिदियम् इति विचार्य पलायितः। उत्तरं, व्याघ्रः व्याघ्रमारी काचिदियम् इति विचार्य पलायितः। तृतीयः प्रश्नः, लोके महतो भयात् कः मुच्यते? लोके महतो भयात् कः मुच्यते? उत्तरं, लोके महतो भयात् बुद्धिमान् मुच्यते। लोके महतो भयात् बुद्धिमान् मुच्यते। अग्रे प्रश्नद्वयमस्ति, तत् पठामः। बुद्धिमती केन उपेता पितृगृहं चलिता इति प्रथमः प्रश्नः। बुद्धिमती पुत्रद्वयेन उपेता पितृगृहं चलिता। व्याघ्रः किं विचार्य पलायितः? व्याघ्रः व्याघ्रमारी काचिदियम् इति विचार्य पलायितः। लोके महतो भयात् कः मुच्यते? लोके महतो भयात् बुद्धिमान् मुच्यते। चतुर्थः प्रश्नः,
जम्बूकः किं वदन् व्याघ्रस्य उपहासं करोति? जम्बूकः किं वदन् व्याघ्रस्य उपहासं करोति? उत्तरं जम्बूकः महत् कौतुकम् आवेदितं यत् मानुषात् अपि बिभेषि इति वदन् व्याघ्रस्य उपहासं करोति। उत्तरं लिखन्तु। जम्बूकः हाइफन महत् कौतुकम् आवेदितं महत् कौतुकम् आवेदितं यत् मानुषात् अपि बिभेषि इति वदन् व्याघ्रस्य उपहासं करोति। पुनरेकवारं पठामि। उत्तरं जम्बूकः महत् कौतुकम् आवेदितं यत् मानुषात् अपि बिभेषि इति वदन् व्याघ्रस्य उपहासं करोति। अन्तिमः प्रश्नः अर्थात् द्वितीय अभ्यासस्य अन्तिमः प्रश्नः। एषः प्रश्नः अपि पूर्णवाक्येन लेखनीयः। बुद्धिमती शृगालं किम् उक्तवती? बुद्धिमती शृगालं किम् उक्तवती? बुद्धिमती शृगालं किम् उक्तवती? उत्तरं पठामि। उत्तरं बुद्धिमती शृगालं रे रे धूर्ता त्वया पूर्वं मह्यं मीन्स टू मी मह्यं व्याघ्रत्रयं दत्तं स्पष्टं लिखन्तु। दत्तम् अद्य एकम् आनीय कथं यासि इति उक्तवती। पुनरेकवारं पठामि। बुद्धिमती शृगालं रे धूर्ता त्वया पूर्वं मह्यं व्याघ्रत्रयं दत्तम् अद्य एकम् आनीय कथं यासि इति उक्तवती। एवम् अस्माभिः एकपदेन उत्तरता इत्यत्र पञ्चप्रश्नानाम् उत्तरं दत्तम्। एवमेव पूर्णवाक्येन उत्तरता इत्यत्रापि पञ्चानां प्रश्नानाम् उत्तरं दत्तम्। एवम् अस्माभिः अद्य दशमीकक्षायाः द्वितीयपाठस्य अभ्यासः एतावत्पर्यन्तं सम्पादितः। अग्रिमकक्षायाम् अग्रिम अभ्यासस्य सम्पादनं कुर्मः। भवन्तः यदि इतोपि अधिकतया ज्ञातुम् इच्छन्ति चेत् अथवा ये वीडियोस् भवद्भिः पूर्वं न दृष्टाः तान् अपि यदि द्रष्टुम् इच्छन्ति तर्हि मम यूट्यूब चैनल केजी माहेशं संस्कृतं दिस चैनल सब्सक्राइब कर्तुं शक्नुवन्ति। My dear boys, if you want to know the previous videos and you want to know the things better, you can also subscribe to my YouTube channel KG Mahesham Sanskritam. My channel name is Mahesham Sanskritam. You can subscribe to my channels. If you like the lessons, you can put the like button
and you can press the bell button to subscribe it. शुभं भवतु, सर्वेभ्यः मङ्गलम् अस्तु, धन्यवादाः। इतोपि व्याकरणांशान् पठन्ति चेत् मम मित्रस्य KCP संस्कृतगुरु इत्यस्यापि चानल् भवन्तः द्रष्टुं शक्नुवन्ति। धन्यवादाः।